अथ आमन्त्रणोत्तवस्तोत्रम् आमन्त्रणम् ते निगमोक्तमन्त्रैस्तन्त्रप्रवेशाय मनोहराय श्रीरामचन्द्राय सुखप्रदाय करोम्यहम् त्वम् कृपया गृहाण सत्याधिराजार्चितपादपद्मश्रीमध्वसम्पूजितसुन्दराङ्ग श्रीभार्गवी श्री सन्नुतमन्दहास श्रीव्यातदेवाय नमो नमस्ते अनन्तरूपैरचितादिभिश्चपरादिभिः श्री बृहति सहस्रैः विश्वादिभिश्चैव सहस्ररूपैर्नारायणात्यष्टशतैरजात्यैः एकाधिपञ्चाशदितैष्टरूपैश्रीकेशवाद्यैश्च चतुस्सुविंशैः मत्स्यादिभिस्त्वच्छदशस्त्वरूपैर्विश्वादिभिश्चाष्टभिरग्ररूपैः तथा निरुद्धादिचतुस्वरूपैर्गोब्राह्मणश्रीतुलसीनिवासैः मन्त्रीशरूपैः परमाणुपूर्वसंवत्सरान्तामलकालरूपैः ज्ञानादितैस्थावरजङ्गमस्थैरव्याकृताकाशविहाररूपै दशानिरुद्धरूपेण तक्ष्मोदगतेन तुष्टैः प्रत्युम्नसङ्कर्षणनामकाभ्याम् भोक्तृत्स्थिताभ्याम् भुजिशक्तिदाभ्याम् श्रीवासुदेवेन नभस्थितेन ह्यभीष्टदेनाखिलसगुणेन अश्वादिसज्ञानगतेन नित्यमारूढरूपेण सुसौख्यदेन विश्वादिजाग्रद्विनियामकेन स्वप्नसपालेन गतैजतेन प्राज्ञेन सौशुक्तिकपालकेन तुर्येण मूर्ध्निश्चितियुक्परेण आत्मान्तरात्मेत्यभिधेन

मेरुस्थ किंसुग चक्र ग्रह ग्रहा्रहिभकै नारायणी पूर्वधूरूपैस्त्रिधामस्थ श्रीरामचंद्रखिल श्री सत्गुणा देतापते श्री परमावतारमाबादिधिर्भ ब्रह्ममुखैतदेवै दिक्पालकैस्ताक अनंत कौक्ष संपूर्ण स भक्त दयामबुराशे सत्याधिराज आर्यह श्रीमद्वृत्पंकजकोशवास मदबिम्बरोपेण भवैक्यशाली ता मन्त्रित नमो नमस्ते वराक्षताङ्कान्तनमुद्रिकाश्च मन्त्रेण हें नष्ट शके निधाय सीतापते पुरतश्रुते तु प्रदध्युरेवं भगवत्त्वरूपम् हिरण्यरूपत्तहिरण्यसन्द्रगपान्नपात्तेदु हिरण्यवर्णः हिरण्ययात्पर्योनिर्नि वसिष्ठोत्तमवस्त्राणि भूषणैरप्यलं कुरु कुर्वन्नोत्तमत्यन्तमस्मदीयं मघं यज वसिष्वाहि नियेभ्य वस्त्राण्यूर्जाम्पदे नो यज आमन्त्रितोऽसि देवेश पुराणपुरुषोत्तम मन्त्रेशैर्लोकपालैश्च सार्धम् देवगणैः श्रिया श्रिकालपूजा तु दयार्द्रदृष्ट्या मयार्पितम् दार्हणमाशु सत्त्वम् ग्रहाणलोकाधिपते ममापराधान् सकलाम् क्षमक्व श्रीमत्सत्यप्रमोदार्य निवाक्यनिलेशिता सत्यज्ञानानन्दगुणः श्रीयताम्बादरायणः इति आमन्त्रणो